इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्य वार्ताः। उपराष्ट्रपति पदाय विपक्षीदलानां प्रत्याशीभूता मार्गरेट अल्वा अद्य स्वीयं नामांकनम् अयच्छत्। राष्ट्रपति निर्वाचनस्य मतानां गणना संसद भवने गुरुवासरे भविष्यति। वाणिज्योद्योगयोः मन्त्री पीयूष गोयलः उक्तवान् यत् भारतम् अफ्रीका च जलं सज्जीकरणवस्तूनि स्वास्थ्यचिन्ता शिक्षा सौरऊर्जा आदिषु विविधेष् क्षेत्रेष् आर्थिक समाधानाय मिलित्वा कार्यं करिष्यतः। केन्द्रप्रशासनेन कृष्योत्पादन विषये न्यूनतम समर्थन मूल्यस्य निर्धारणाय एका समितिः गठिता। अद्य बांग्लादेशस्य ढाका नगरे जनरल मनोज पाण्डेय बांग्लादेशस्य प्रधानमन्त्रिणा शेख हसीनया सह मिलितवान्। अपि च श्रीलंकायां राष्ट्रपतिपदस्य निर्वाचन प्रक्रियायां श्वः मतदाने कार्यवाहक राष्ट्रपतिः रानिल विक्रमसिंघे अनुरा कुमारा दिशनायकः दुल्लास अल्ला परुमा इत्येषां मध्ये प्रतिस्पर्धा भविष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। उपराष्ट्रपति पदाय विपक्षीदलानां प्रत्याशी भूता मार्गरेट अल्वा अद्य स्वीयं नामांकनम् अयच्छत्। सा कांग्रेस दलनेता राहुल गांधी, राष्ट्रवादी कांग्रेस समूहाध्यक्षः शरद पवारः, मार्क्सवादी कम्युनिस्ट पार्टीति दलस्य महासचिवः सीताराम येचुरी, डीएमके दलस्य तिरुचि शिवा, शिवसेनायाः संजय राउतः, भारतीय कम्युनिस्ट पार्टीति समूहस्य नेता डी राजा सहित वरिष्ठ विपक्षि नेतृणाम् उपस्थित्यां नामांकनम् अयच्छत्। एनडीए इति समूहस्य उपराष्ट्रपतिपदस्य प्रत्याशी जगदीप धनखड़ः ह्यः स्वीयं नामांकनं दत्तवान्। निर्वाचन प्रक्रिया च अगस्त मासस्य षड् दिनांके भविष्यति। राष्ट्रपति निर्वाचनस्य मतानां गणना संसद भवने गुरुवासरे भविष्यति। भारतस्य नवीन राष्ट्रपतेः निर्वाचनाय ह्यः दिल्ल्यां संसद भवने राज्य विधानसभासु राष्ट्रे अन्य निर्दिष्ट स्थानेषु च मतदानं सम्पन्नम् अभवत्। राष्ट्रपतेः निर्वाचनाय मतदाने 99%+ मतदानम् अभवत्। झारखण्ड राज्यस्य पूर्व राज्यपाल भूता द्रौपदी मुर्मुवर्या राष्ट्रपतिपदस्य निर्वाचने एनडीए इत्यस्य समूहस्य प्रत्याशिनी अस्ति। यद्यपि पूर्व केन्द्रीय मन्त्री यशवन्त सिन्हा अपि अस्मै शीर्षपदाय संयुक्त विपक्षि प्रत्याशित्वेन निर्वाचन प्रक्रियायां सन्नद्धः अस्ति। अद्य नवदेहल्यां भारत अफ्रीका विकास सहयोग इत्यस्योपरि सीआईआई एक्जिम बैंक कॉन्क्लेव इति वित्तकोष सभायां वाणिज्योद्योगयोः मन्त्री पीयूष गोयलः उक्तवान् यत् भारतं अफ्रीका च जलं सज्जीकरणवस्तूनि स्वास्थ्यचिन्ता शिक्षा फिनटेक सौरऊर्जा च एतादृक्षु विविधेष् क्षेत्रेष् आर्थिक समाधानाय मिलित्वा कार्यं करिष्यतः। तेन उक्तं यत् नरेन्द्र मोदी प्रशासनं अफ्रीका राष्ट्राय सर्वोच्च प्राथमिकतां ददाति। श्रीगोयलः उक्तवान् यत् अफ्रीका राष्ट्रेण सह भारतस्य सम्बन्धः विश्वासे परस्पर चिन्तनेष् आधारितोऽस्ति। केन्द्र सर्वकारेण न्यूनतम समर्थन मूल्ये पूर्व कृषि सचिवस्य संजय अग्रवालस्य अध्यक्षतायां एकस्याः समितेः गठनं कृतम्। समित्यां नीति आयोगस्य कृषि सदस्यः रमेश चन्द्रः, भारतीय आर्थिक विकास संस्थानस्य कृषि अर्थशास्त्री सीएससी शेखरः, आईआईएम अहमदाबाद इति राज्यस्य सुखपाल सिंहः, कृषि निवेश अथ मूल्य आयोगस्य वरिष्ठः सदस्यः नवीन पी सिंहः च सम्मिलिताः सन्ति। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र,
अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अद्य बांग्लादेशस्य ढाका नगरे जनरल मनोज पाण्डेयः बांग्लादेशस्य प्रधानमन्त्रिणा शेख हसीनया सह मिलितवान्। सः मीरपुरे रक्षा सेवा नियन्त्रण अथ च स्टाफ महाविद्यालये सशस्त्र सेना युद्ध पाठ्यक्रमस्य विषये छात्राणाम् अधिकारिणां च पुरतः भारतस्य सुरक्षा विषये व्याख्यानं दत्तवान्। जनरल पाण्डेयः बांग्लादेशे इंस्टीट्यूट ऑफ पीस सपोर्ट एंड ऑपरेशन ट्रेनिंग क्षेत्रस्य परिभ्रमणम् अपि कृतवान्। थलसेनाध्यक्षः बांग्लादेशस्य चतुर्दिवसीय आधिकारिक यात्रायाम् अस्ति। श्रीलंका राष्ट्रे राष्ट्रपतिपदस्य निर्वाचन प्रक्रियायां श्वः मतदानाय कार्यवाहक राष्ट्रपतिः रानिल विक्रमसिंघे, अनुरा कुमारा दिशनायकः, दुल्लास अल्लापरुमा च इत्येतेषां मध्ये प्रतिस्पर्धा भविष्यति। सदनस्य नेता दिनेश गुणवर्धने इति रानिल विक्रमसिंघे इत्यस्य प्रस्तावम् अस्थापयत् तथा तस्य नाम्नः समर्थनं मानुषा नानायकारा अकरोत्। तत्रैव विपक्षस्य नेता साजिथ प्रेमदासा प्रतिस्पर्धायाः बहिः गमनं सुनिश्चितम् अकरोत्। वस्तु सेवाकर वृद्धिम् आलक्ष्य विपक्षस्य विरोधेन संसदः स्थगनम् अभवत्। लोकसभायां सदनगोष्ठ्याः प्रारम्भे सति कांग्रेसदलनेता अधीर रंजन चौधरी कराधानेषु वृद्धिं प्रति विचारस्थापनाय प्रयत्नम् अकरोत्, परन्तु अध्यक्षः ओम बिड़ला तस्मै विचारस्थापनाय अनुमतिं न दत्तवान्। कांग्रेस डीएमके तृणमूल कांग्रेस च दलानां सदस्याः मूल्यवृद्धि विषयेषु सर्वकारं विरुध्य कोलाहलं कुर्वन्तः सदने अग्रे आगच्छन्। अध्यक्षः सदस्यान् प्रति वारंवारं आग्रहं कृतवान् यत् ते स्वीयेषु आसनेषु उपविशेयुः, परन्तु तेषाम् आग्रहः निष्प्रभावी अभवत्। श्री बिड़ला उक्तवान् यत् नियमानुसारं सदने फलकानि आदाय आगमनस्य अनुमतिः नास्ति, परं घोषं घोषयन्तः विपक्षिणः कोलाहलं न पिहितवन्तः। तत्पश्चात् संसदः स्थगनं कृतम्। राज्यसभायामपि स्थितिः समाना एव आसीत्। अद्य प्रातःकाले सदनसंगोष्ठ्याः प्रारम्भात् पूर्वं सभापतिः एम वेंकैया नायडुः मूल्यवृद्धौ कांग्रेसदलस्य आम आदमी पार्टीति दलस्य अन्य विपक्षिसदस्यानां च स्थगनप्रस्तावस्य सूचनाम् अस्वीकृतवान्। तत्पश्चात् कांग्रेसदलस्य आम आदमी पार्टीति दलस्य डीएमके इत्यस्य च सदस्याः सदने कोलाहलं प्रारम्भं कृतवन्तः, तेन कारणेन सदनस्य स्थगनम् अभवत्। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः स्पष्टं कृतवान् यत् सर्वकारः सूचना संचार माध्यमानां कार्येषु हस्तक्षेपं न करोति। श्रीठाकुरः उक्तवान् यत् सर्वकारः प्रेस इत्यस्य स्वतन्त्रतायाः विषये भारतस्य स्थानं 80+ देशानां क्रमे अन्तिम 30 राष्ट्रेष् अस्तीति विषये सहमतिं न प्रकटितवान्। लोकसभायाम् एकस्य प्रश्नस्य लिखितोत्तरे श्रीठाकुरवर्यः उक्तवान् यत् एषा सारणी विदेशस्य असर्वकारिक संघेन रिपोर्ट्स विदाउट बोर्डर्स इत्यनेन प्रकाशितम्, परन्तु सर्वकारः एतस्य संघटनस्य विचारं प्रति सहमतः नास्ति। स उक्तवान् यत् सर्वकारस्य नीतिः संचाराणां स्वतन्त्रता विषये उदारा सुनिश्चिता च अस्ति। प्रशासनम् अद्य स्पष्टम् अकरोत् यत् कथमपि जनसंख्या नियन्त्रणाय देशः संवैधानिक निर्णय स्वीकरणदिशि विचारं न करोति इति। विषयेऽस्मिन् स्वास्थ्य परिवार कल्याण मन्त्री डॉ भारती प्रवीण पवार वर्यया एकस्मिन् लिखितोत्तरे घोषणैषा कृता। मन्त्री राज्यसभायाम् उक्तवती यत् प्रशासनस्य लक्ष्यं 45+2000 यावत् राष्ट्रिय परिवार नियोजन कार्यक्रमस्य प्रचालनमस्तीति। अद्य सर्वोच्च न्यायालयेन अग्निपथ चयन प्रक्रिया इति विषयिका याचना दिल्ली उच्च न्यायालयं प्रति स्थानान्तरिता। न्यायमूर्तिः डीवाई चन्द्रचूड, न्यायमूर्तिः सूर्यकान्तः, न्यायमूर्तिः एएस बोपन्ना च उक्तवन्तः यत् एतावती संख्यायां याचिकाः अस्मिन् विषये नावश्यकाः सन्ति। न्यायालयेन सर्वाः समानाः अभ्यर्थनाः सर्वोच्चन्यायालयतः उच्चन्यायालयं प्रति स्थानान्तरणाय निर्दिष्टाः इति वार्ताः।